सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ मौनव्याख्या प्रकटित परब्रह्म तत्त्वं निवानम् वैशिष्टान्ते वसदृशिगणै आवृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मारामं मुदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषन्नं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूले वृद्धाः शिष्या गुरुर्यवा गुरोस्तु मौनं व्याख्यानम् शिष्यास्तु छिन्नसञ्चयाः निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिः इव उद्भूतं यथा निद्रया यसाक्षात्कृते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये बीजस्यान्तः इव अङ्कुरो जलदिदं प्राप्निर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावी इव विजृम्भयति अपि महायोगी इव यस्वेच्छया तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकम् असत्कल्पार्थकं भासते साक्षात् तत्त्वमसि इति वेदवचसा यो बोधयति आश्रितान् यः साक्षात् करणात् भवेत् न पुनरावृत्तिः भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये नानाछिद्रघटोदरस्थित महादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तम् अनुभाति एतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये देहं प्राणमपि इन्द्रियाणि अपि शलां बुद्धिं शून्यं विदुः स्त्रीबालान्धजड उपमहतु अहम् इति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पित महाव्यामोह संहारिणे तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दु सदृशो माया समाच्छादनात्
सन्मात्रकरणोपसंहरणतो यो भूषुषुप्तः पुमान् प्राकस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। बाल्यादिषु अपि जाग्रदादिषु तथा सर्वासु अवस्थासु अपि यावृत्तासु अनुवर्तमानम् अहम् इति अन्तःस्फुरन्तम् सदा स्वात्मानं प्रकटीकरोति भजताम् यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्रादि आत्मना भेदतः स्वप्ने जाग्रति वा य एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। भूरम्भांस्यनलो अनिलो अम्बरम् अहर्नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदम् यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परस्माद् विभो तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदम् यस्मादमुष्मिन् स्तवे तेनास्य श्रवणादर्थमननात् ध्यानात् च संकीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यात् ईश्वरत्वं स्वतः सिद्धे तत्पुनः अष्टधा परिणतं च ऐश्वर्यम् अव्याहतम्। ओमिति श्रीमच्छङ्कर भगवत्पादकृतम् श्रीदक्षिणामूर्तिस्तोत्रम्। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा